सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द। ॐ नमो भगवते वासुदेवाय इति श्रीमद्भागवतमहापुराणं सप्तमस्कन्धः अथ षष्ठोऽध्यायः। प्रह्लाद उवाच कौमाराचरेत् प्राज्ञो धर्मान् भागवतान् इह दुर्लभं मानुषं जन्म तदभ्यध्रुवमर्थधं यथा हि पुरुषस्येह विष्णोः पादोपसर्पणं यदेष सर्वभूतानां प्रियात्मेश्वरः सुहृत् सुखमैन्द्रियकं दैत्या देहयोगेन देहिनां सर्वत्र लभ्यते दैवाद् यथा दुःखमयत्नतः तत्प्रयासो न कर्तव्यो यथायुर्व्ययः परं न तथा विन्दते क्षेमं मुकुन्दचरणाम्बुजं ततो यतेत कुशलः क्षेमाय भयमाश्रितः शरीरं पौरुषं यावत् न विपद्येत पुष्कलं पुंसो वर्षशतं हि आयुः तदर्धं चाचितात्मनः निष्फलं यदसौ रात्र्यां शेतेन्दं प्रापितस्तमः मुग्धस्य बाल्ये कौमारे क्रीडतो याति विंशतिः जरयाग्रस्तदेहस्य यात्यकल्पस्य विंशतिः दुरापूरेण कामेन मोहेन च बलीयसा शेषं गृहेषु सक्तस्य प्रमत्तस्यापयातिः को गृहेषु पुमान् सक्तम् आत्मानम् अजितेन्द्रियः स्नेहपाशैर्दृढैर्बद्धम् उत्सहेत विमोचितुं कोऽन्वर्त तृष्णां विसृजेत् प्राणेभ्योऽपि य ईप्सितः यं क्रीणाद्यसुभिः प्रेष्टैः तस्करसेवको वनिक् कथं प्रियायानुकम्पितायाः सङ्गं रहस्यं रुचिरांश्च मन्त्रान् सुहृत्सु च स्नेहसितशिशूनां कलाक्षराणामनुरक्तचित्तः पुत्रान् स्मरंस्ताद्दुहितॄर्हृदय्या भ्रातॄन् स्वश्रूर्वा पितरौ च दीनौ गृहान् मनोज्ञोरुपरिच्छदांश्च वृत्तिश्च कुल्याः पशुभृत्यवर्गान् त्यजेत कोशस्पृथिवेहमानः कर्माणि लोभाधवितृप्तकामः औपत्स्यजैह्यं बहुमन्यमानः कथं विरज्येत दुरन्तमोहः कुटुम्बपोषाय वियन्निजायुः न बुध्यतीर्थं विहतं प्रमत्तः सर्वत्र तापत्रयदुःखितात्मा निर्विद्यते न स्वकुटुम्बरामः वित्तेषु नित्याभिनिविष्टचेता विद्वांश्च दोषं परवित्तहर्तुः प्रेत्येह चाताभ्यजितेन्द्रियस्तद् अशान्तकामो हरते कुटुम्भी विद्वानपीतं दनुजाः कुटुम्बं पुष्णन् स्वलोकाय न कल्पते वै यस्वीयपारक्य विभिन्नभावः तमः प्रपद्येत यथा विमूढः यतो न कश्चित् क्वच कुत्रचिद्वा दीनस्वमात्मानमलं समर्थः विमोचितुं कामदृशां विहार क्रीडामृगो यन्निगडो विसर्गः ततो विदूरात् परिहृत्य दैत्या दैत्येषु सङ्गं विषयात्मकेषु उपेतनारायणमादिदेवं समुक्तसङ्गैरीशितोपवर्गः न हि यच्युतं प्रीणयतो बहुवायासोऽसुरात्मजाः आत्मत्वात् सर्वभूतानां सिद्धद्वादीह सर्वतः परावरेषु भूतेषु ब्रह्मान्तस्तावरादिषु पौतिकेषु विकारेषु भूतेष्वतमहत्सु च गुणेषु गुणसाम्ये च गुणौ यतिकरे तथा एक एव परो हि आत्मा भगवान् ईश्वरो व्ययः
प्रत्यगात्मस्वरूपेण दृश्यरूपेण च स्वयं व्याप्य व्यापकनिर्देश्यो यनिर्देश्यो विकल्पितः केवलानुभवानन्दस्वरूपः परमेश्वरः माययान्तर्हितेश्वर्य ईयते गुणसर्गया तस्मात् सर्वेषु भूतेषु दयां कुरुत सौहृदम् आसुरं भावमुन्मुच्य यया तुष्यत्यदोक्षजः तुष्टे च तत्र किमलभ्यमनन्तवाध्ये किं तैर्गुणव्यतिकरादिह ये स्वसिद्धाः धर्मादयः किमगुणेन च काङ्क्षितेन सारञ्जुषां चरणयोर्वुपघायतां नग धर्मार्थकाम इति यो विहितस्त्रिवर्ग ईक्षात्रयी नयधमौ विविधा च वार्ता मन्ये तथेतदखिलं निगमस्य सत्यं स्वात्मार्पणं स्वसुहृतः परमस्य पुंसः ज्ञानं तथेतदमलं दुरवापमाह नारायणो नरसकः किल नारदाय एकान्तिनां भगवतस्तदकिञ्चनानां पादारविन्दरजसाप्लुतदेहिनां स्यात् श्रुतमेतन्मया पूर्वं ज्ञानं विज्ञानसंयुतं धर्मं भागवतं शुद्धं नारदाद् देवदर्शनात् दैत्यपुत्राऊचुः प्रह्लादत्वं वयं चापि नर्तेन्यं विद्महे गुरुं एताभ्यां गुरुपुत्राभ्यां बालानामपि ईश्वरो बालस्यान्तः पुरस्तस्य महत्सङ्गो धुरन्वयः चिन्तिनः संशयं सौम्य स्याच्चेद्विश्रम्भकारणम् ॐ इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां सप्तमस्कन्धे प्रह्लादानुचरिते षष्ठोऽध्यायः। ॐ नमो भगवते वासुदेवाय।